श्री कनकधारास्तवम् अङ्गम् हरे पुलगूषणमाश्रयन्ति ्यदास्तु मम मङ्गलदेवदाया मुग्धा मुहुर्विदधि वदने मुरारे प्रे भद्रपा प्रणिहिदानी गदागदानि मालादृशोन्मधुकरीव महोल्पलेया सा मे श्रियन् दिशदो सागरसम्भवायाः आ मिलिदार्थमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेष अनङ्गतन्त्रम् आगे करस्थित कनीनिक पक्ष्मनेत्रम् भूतै भवेन्म भुजङ्गषयाङ्गनाय बाकुन्दरे मधुजिद श्रुतकौस्तुभे क्षमाला कल्याणमावहतु मे कमला लयाय कालाम्बुदाळि ललिदोरसि कैडभारेर्थाधरे स्फुरदिया तडिदङ्गदेव मा दुःसमस्त जगदाम् महनीयमक्षि भद्राणि मे दिशदु भार्गवनन्दनाया प्राप्तम् पदम् प्रथमत खलु यत्प्रभावात् मङ्गल्यभाजि मधुमाधिनिमन्मथेन मय्यापदेतदिह मन्दरमीक्षणार्थम् मन्दाक्षसाक्षि मगरालय कन्यगाया विश्वामरेन्द्र पदविभ्रम दानदक्षम् आनन्दहेदुरधिगम् मयि क्षणमीक्षणार्थीवरोदर सहोदरमिराया इष्टाविशिष्ट मदयोदयार्द्र दृष्ट्या त्रिविष्टवपदम् सुलभम् लभं दे दृष्टिप्रसृष्ट कमलोदर कि कृषिष्ट मम पुष्करविष्टराया दद्यादयानुभवनो द्रविणाम्बुधारा अस्मिन्न किञ्जन निहङ्गशिसौ निषण्णे चिराय दूरम् नारायणप्रणयने नयनाम्बुवाह गीर्देव देदि गरुडध्वज भामिनीदि शशिशेखरवल्लभेदि सृष्टिस्थिति प्रलयसिद्धिषु संस्थितायै तस्य नमस्त्रिभुवनैक गुरोस्तरुणे श्रुत्ये नमोऽस्तु शुभ कर्मफलप्रसूत्ये रते नमोऽस्तु रमणीय शक्ते नमोऽस्तु शतवस्त्र पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभा नराय नमोस्तु दुग्धोदधि जन्म भूक्ति नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डल नायिकायै नमोस्तु देवादिदयापरायै नमोस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोस्तु विष्णुरुसिस्थिदायि दामोदरवल्लभायै नमोऽस्तु कान्दे कमलेक्षणायै नमोस्तु भूते भुवनप्रसूते नमोस्तु देवादिभिरर्चिदायै भुवन नमोस्तु नन्दात्मजवल्लभाये सम्बल्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदान विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिदाहरणोद्यदानि मामेव मादरनिशं कलयन्तु मान्ये सरसि जने ंशुग्रन्थमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिगरी प्रसीदमख्यम् दीर्घस्थिभि कनककुम्भ मुखावसृष्ट स्वर्वाकिनी विमलचारु जलाप्लुदाङ्गी नमामि जगदाम् जननीमशेष लोकाधिनाथ गृहिणीमृदाब्धिपुत्रीम् कमले कमलाक्षवल्लभेते करुणा पूरतरङ्गिदैरपाङ्गै अवलोकय मामकिञ्चनानाम् प्रथमम् पात्रमकृत्रिमम् दयाया देवी प्रसीद जगदीश्वरी लोकमादः कल्याण i ah, विभूतिरपाङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवदाया मुग्धा मुहुर्विदधि वदने मुरारे प्रे भत्रपा प्रणिहिदानि गदा गदानि मधुकरीव महोल्पलेया सा मे श्रियम् दिशदो सागरसम्भवायाः आ बीलिदार्थमधिगम्य मुदा मुकुन्दम् आनन्दमन्दमनिमेष अनङ्गतन्त्रम् आगे गे करस्थितकनीनिक पक्ष्मनेत्रम् भूतै भवेन्मम भुजङ्गषयाञ्जनाय क्षमाला कल्याणमावहतु मे कमला लयाय कालाम्बुदाळि ललिदोरसि कैडभारेर्थाधरे स्फुरदिया तडिदङ्गनेव मा दुःसमस्त जगदाम् महनीयमक्षि भद्राणि मे दिशदु भार्गवनन्दनाया प्राप्तम् पदम् प्रथमत खलु यत्प्रभावात् मङ्गल्यभाजि तदिह मय्यापदेतदिहमन्तरमीक्षणार्थम् मन्दाक्षसाक्षि मगरालय कन्यगाया विश्वामरेन्द्र पदविभ्रम दानदक्षम् आनन्दहेदुरधिगम् मधुविद्विषोवि मयि क्षणमीक्षणार्थम् निन्दीवरोदर सहोदरमिन्दिराया इष्टाविशिष्ट मदयोव्ययादयार्द्र दृष्ट्या त्रिविष्टवपदम् सुलभम् लभम् दे पुष्टिम् कृषिष्ट मम पुष्करविष्टराय दद्यादयानुभवनो द्रविणाम्बुधारा अस्मिन्न किञ्जन निहङ्गशिशौ निषण्णे दुष्कर्मघर्ममपनीयचिराय दूरम् रायन नयनाम्बुवाह गीर्देव देदि गरुडध्वजभामिनीदि शागम् भरीदि शशिशेखरवल्लभेदि सृष्टिस्थिति प्रलयसिद्धिषु संस्थितायै तस्य नमस्त्रिभुवनैक गुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूते रते प्रत्ये नमोऽस्तु रमणीय गुणार्णवायै शक्ति नमोऽस्तु शतवस्त्र पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नाळे गनिभानरायै नमोस्तु दुग्धोदधि जन्मभूतिै नमोस्तु सोमामृत सोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु सार्ङ्गायुधवल्लभायै नमोऽस्तु देवी भृगुनन्दनायै नमोस्तु विष्णोरु रसिस्थिदायै नमोस्तु लक्ष्मी कामलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कान्ते कमलक्षणायै नमोस्तु भूते भुवनप्रसूते नमोस्तु देवादिभिरर्चिदायै नमोस्तु नन्दात्मजवल्लभायै सम्बल्कराणि सकलेन्द्रियनन्दना कलयन्दुमान्ये सरसिजनिलये सरोजहस्ते खवळतरांशुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमख्यम् दीर्घस्थिति कनककुम्भ मुखावसृष्ट स्वर्वाकिनी विमलचारु जलाप्लुदाङ्गी प्रादमामि जगदाम् जननीमशेष लोकाधिनाथ गृहिणीमृदाब्धिपुत्रिम् कमले कमलाक्षवल्लभेते करुणा पूरतरङ्गिदैरभाङ्गै अवलोगय मामकिञ्चनानाम् प्रथमम् पात्रमकृत्रिमम् दयाया। ीद जगदीश्वरी लोकमादः कल्याणगात्रे कमले क्षणजीवनाथे दारिद्र्यभीदहृदयम् शरणागतम् अङ्गम् हरे पुलगूषणमा ल्यदास्तु मम मङ्गलदेवदाया मुग्धा मुहुर्विदधि वदने मुरारे प्रे भत्रपा प्रणिहिदानी गदागदानि मालादृशोन्मधुकरीव महोल्पलेया सा मे श्रियन्दि सदो सागरसम्भवायाः आ मिलिदार्थमधिगम्य मुदा मुकुन्दम् अनङ्गतन्त्रम् गे करस्थित कनीनिक पक्ष्मनेत्रम् भूतै भवेन्म भुजङ्गषयाङ्गनाया बाकुन्दरे मधुजिद श्रुतकौस्तुभे माला कल्याणमावहदु मे कमला लयाय कालाम्बुदाळि ललिदोरसि थाराधरे धाराधरे स्फुरदिया मादु मा जगदाम जगदाम् महनीयमक्षि भद्राणि मे दिशदु भार्गवनन्दनाय प्राप्तम् पदम् प्रथमत खलु यत्प्रभावात् मङ्गल्यभाजि तदिह मय्यापदेतदिहमन्तरमीक्षणार्थम् मन्दाक्षसाक्षि मगरालय कन्यगाया विश्वामरेन्द्र पदविभ्रम दानदक्षम् आनन्दहेदुरधिगम् मधुविद्विषोवि ईषन्निषीदतु मयि क्षणमीक्षणार्थम् निन्दीवरोदर सहोदरमिन्दिराया इष्टाविशिष्ट मदयो व्ययादयार्द्र दृष्ट्या त्रिविष्टवपदम् सुलभम् लभम् दे दृष्टिप्रसृष्ट पुष्टिम् कृषिष्ट मम पुष्करविष्टराय दद्यादयानुभवनो द्रविणाम्बुधारा अस्मिन्न किञ्जन निहङ्गशिशौ निषण्णे दुष्कर्मघर्ममपनीयचिराय दूरम् यणप्रणयिनि नयनाम्बुवाह गीर्देव देदि गरुडध्वजभामिनीदि भरेदि शशिशेखरवल्लभेदि सृष्टिस्थिति प्रलयसिद्धिषु संस्थितायि नमस्त्रिभुवनैक गुरोस्तरुण्ये श्रुत्ये नमोऽस्तु शुभकर्मफलप्रसूत्ये रत्ये नमोऽस्तु रमणीय गुणार्णवायै शते नमोऽस्तु शतवस्त्रनिवेदनायै पुष्टे नमोऽस्तु पुरुषोत्तमवल्लभायै नमोस्तु नाणे गनिभानरायै नमो भायै नमोस्तु पीढिकाई नमोस्तु भूमण्डल नायिकायै नमोस्तु देवादि दयापरायै नमोस्तु शार्ङ्गायुधवल्लभाई नमोऽस्तु देवी भृगुनन्दनाय नमोस्तु विष्णुरुरसिस्थितायै नमोस्तु लक्ष्मी कामलालयायै नमोस्तु दामोदरवल्लभायै नमोऽस्तु कान्दे कमलेक्षणाय नमोस्तु भूते भुवन प्रसूते नमोस्तु देवादिभिरर्चिदायै नमोस्तु नन्दात्मजवल्लभायेबल्कराणि सकलेन्द्रियनन्दना यन्दु मान्ये सरसि जनिलये सरोजहस्ते थवळतरांशुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमख्यम् दीर्घस्थिति कनककुम्भ मुखावसृष्ट स्वर्वाकिनी विमलचारु जलाप्लुदाङ्गी प्रादर्नमामि जगदाम् जननीमशेष लोगाधिनाथ गृहिणीमृदाब्धिपुत्रीम् कमले कमलाक्षवल्लभेते करुणा पूरतरङ्गिदैरभाङ्गै अवलोगय माम किञ्चनानाम् प्रथमम् पात्रमकृत्रिमम् दयाय प्रसीद जगदीश्वरी लोकमादः कल्याणगात्रे कमले क्षणजीवनाथे दारिद्र्यभीदहृदयम् शरणागतम्